वेलकम टू ईपीजी पाठशाला ईपीजी पाठशालां प्रति स्वागतं व्याहरामि। मम नाम रेमिल्ल वेंकटरामकृष्णशास्त्री। अहं हैदराबाद विश्वविद्यालये आचार्यत्वेन कार्यं करोमि। पंचमपत्रे लघुशब्देन्दुशेखरे पूर्वपरसवर्णविधीन् अधिकृत्य अद्य पाठयामि। तत्र एते मुख्यांशाः वर्तन्ते। स्थास्तंभोः पूर्वसवर्णविधिः उदस्तास्तंभोः पूर्वस्य इत्यनेन स्थास्तंभोः पूर्वसवर्णः विधीयते। एवं झयोः इति सूत्रेण हस्य पूर्वसवर्णः विधीयते। एवं अनुस्वारस्य यै परसवर्णः इत्यनेन परसवर्णः विधीयते। इत्येते अंशाः मुख्यतया बोध्यन्ते। उदस्तास्तंभोः पूर्वस्य इति सूत्रम्। उदः स्थास्तंभोः पूर्वस्य इति पदच्छेदः। अनुस्वारस्य यै परसवर्णः इति सूत्रात् सवर्णग्रहणं यः सम्बध्यते। अनुस्वारस्य यै परसवर्णः इति सूत्रे परसवर्णः इति विभागः। तत्र परा इति लुप्तषष्ठीकं पदम् इत्युच्यते। सवर्णः इति भिन्नं पदम्। अतः स्वरितत्वप्रतिज्ञया सवर्णग्रहणं ततः अत्र अनुवृत्त्या स्वीक्रियते। अतएवोक्तमत्र अनुस्वारस्य यै परसवर्णः इति सूत्रात् सवर्णग्रहणं यः सम्बध्यते इति। उदः इति पञ्चम्यन्तं पदम्। अतः तस्मादित्युत्तरस्य इति परिभाषया उदःपरयोः इत्यर्थः लभ्यते। एवञ्च उदःपरयोः स्थास्तंभोः पूर्वसवर्णः स्यात् इति सूत्रार्थः फलति। आदेः परस्य इति परिभाषया परस्य यद्विहितं तत् तस्यादेर्बोध्यम् इत्युक्तत्वेन परस्य आदेः अर्थात् स्तम्भशब्दयोः आदेः सकारस्य पूर्वसवर्णः भवति इति तात्पर्यम्। अत्र उदाहरणम् उत्थानम् इति। उदु स्थानम् इत्यवस्थायाम् अनेन सूत्रेण उदःपरस्य स्थाशब्दस्य आदेः सकारस्य पूर्वसवर्णः भवति। तत्र पूर्वः दकारः, तस्य सवर्णाः वर्गजाः त थ द ध न इत्येते तवर्गीयाः। तत्र सकारः अघोषः, श्वासः, विवारप्रयत्नकः। एवं सकारः महाप्राणः। एवं रीत्या अघोषस्य, श्वासस्य, विवरणस्य, विवारप्रयत्नकस्य, महाप्राणस्य सकारस्य स्थाने तादृश एव पूर्वसवर्णः तवर्गीयः थकारः भवति। तत्र सकारथकारयोः अघोष श्वास विवारप्रयत्नैः समनीयतत्वेन अव्यभिचारात् अघोषस्य इत्येतन्मात्र उक्तावपि न क्षतिः। मूले अत्र अघोषस्य सकारस्य थकारः इत्युक्तं। तत्र अघोषस्य इत्येतावन्मात्रोक्तावपि न कापि क्षतिः। कुत इति चेत् सकारथकारयोः उभयोः कोऽपि प्रयत्नभेदः नास्ति। अघोषश्वास विवार प्रयत्नरूपं त्रितयम् उभयोः अपि समानमेव। अतः समनीयतत्वेन अव्यभिचारात् मूले अघोषस्य इत्येवम् उक्तं। तथा उक्तावपि न क्षतिः इति तात्पर्यम्।
तथा च सकारस्य थकारादेशे उदु थु थानम इति जाते झरोझरि सवर्णे हलःपरस्य झरो लोपः स्यात् सवर्णे झरि इत्यर्थकेन अनेन सूत्रेण थकारस्य वा लोपे कृते उदुत्थानम् इति जाते दकारस्य खरिचा खरिपरे झलां चरस्युः इत्यर्थकेन एतत् सूत्रेण चिर्त्वे तकारे कृते उत्थानम् इति रूपं भवति। अत्र झरोझरि सवर्णे इत्यनेन थकारस्य लोपाभावपक्षे उत्थानम् इति द्विथकारकं रूपं भवति। तदानीम् आदेशस्य थकारस्यैव श्रवणं भवति, न तु तस्य खरिचा इति सूत्रेण चर्त्वं भवति। तत्र उदुस्थानमित्यत्र सकारस्य स्थाने उदस्तास्तम्भोः पूर्वस्य इत्यनेन थकारादेशः आगतः। तस्य लोपपक्षे उत्थानम् इति एकथकारकं रूपं भवति। लोपाभावपक्षे एकथकारकं द्विथकारकं रूपं भवति। तत्र थकारस्यैव श्रवणम् आदेशस्य थकारस्य खरिचा इति सूत्रेण चर्त्वं तु न भवति। कुत इति चेत् त्रिपाद्यामपि पूर्वत्रासिद्धमित्यनेन त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं स्यात् इत्युक्तत्वात् त्रिपाद्याम् उदस्तास्तम्भोः पूर्वस्य इति शास्त्रस्य परत्वात् चर्त्वं प्रति थकारस्य असिद्धत्वात् खरिचा इति चर्त्वं न भवति। अतः थकारश्रवणमेव रूपे उत्थानमित्यत्र दृश्यते। अत्र नागेशाशयः हलोयमां यमिलोपः इति सूत्रे भाष्ये नादिन्याक्रोशे पुत्रस्य इत्युत्तरं क्रमेण उदस्तास्तम्भोः पूर्वस्य षष्ठोटि अभ्यासे चर्चा झरोझरि सवर्णे इति सूत्राणां भाष्यकृता क्रमः कश्चन उपपादितः। तथा उपपादनात् तत्पाठक्रमानुसारेण थकारस्य असिद्धत्वाभावेन चर्त्वं भवत्येव। तथा च उत्थानम् इत्यत्र आदेशस्य थकारस्य स्थाने खरिचा इत्यनेन चिर्त्वे कृते उत्थानम् इति द्विथकारकम् एकथकारकं रूपं भवति। अतएव उत्पूर्वस्कंदे रोगे उपसंख्यानम् उत्कंदो रोगः इत्यत्र तकार घटित रूपं नाम सकारस्य थकारे तत्र विद्यमान थकारस्य चिर्त्वे तकारघटितं चर्त्वघटितं रूपं भाष्ये संगच्छते। मूले थस्य असिद्धत्वात् चर्त्वन्ना इति असिद्धत्वकथनं तु प्राचाम्मतानुरोधेन इत्यवगन्तव्यम्। इदानीं झलोझलि इति सूत्रेणैव लोपात् उत्थानमिति रूपसिद्धौ सूत्रारंभः किमर्थम् इत्याक्षेपे सूत्रारंभम् एवं समर्थ्यते। ननु उदुस्थानम् इत्यादौ झलोझलि इति सूत्रेणैव सकारलोपात् उत्थानमित्यादि रूपसिद्धौ इदं सूत्रं व्यर्थम् इति चेत् अत्र एवं समाधानमुच्यते। झलादौ प्रत्यये परे एव लोपः इति अनेन ज्ञापनात् न दोषः। नाम झलोझलि इत्यत्र प्रत्यये इत्यनुवर्च्य झलादौ प्रत्यये परे झलो लोपः स्यात् इत्यर्थोक्तेः
जलादौ प्रत्यये परे एव लोपः भवति। अत्र जलादिप्रत्ययपरकत्वाभावात् जलोजली इत्यनेन लोपः सकारस्य लोपः न भवति। अतः उत्थानम् इति रूपसिद्ध्यर्थं सूत्रम् आवश्यकमेव। इदञ्च अनेनैव सूत्रेण ज्ञापनात् न दोषः। ज्ञापनोत्तरम् अत्र जलादिप्रत्ययपरकत्वाभावात् लोपो न भवति इति सूत्रं स्वांसे चरितार्थं भवति। उदस्थात् उत् अस्थात् स्थाधातोः लुङि अस्थात् इति रूपं। तत्र अस्थात् इति अडागमविशिष्टस्य यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति परिभाषया स्थाशब्दत्वेन ग्रहणात् उदस्थात् इति रूपं न भवति। तत्र अडागमविशिष्टस्य अस्था इत्यस्य स्थाशब्दत्वेन ग्रहणे अनेन सूत्रेण उदस्थास्तंभोः पूर्वस्य इत्यनेन सूत्रेण सकारस्य थकारादेशे उदस्थात् इति रूपं न सिद्ध्येत् इति चेत् अत्र एवं समाधानम् उच्यते। निर्दिश्यमानस्य आदेशा भवन्ति इति परिभाषया निर्दिश्यमानस्य एव आदेशाः भवन्ति। अत्र सूत्रे स्था इति निर्दिष्टः। अतः स्था इत्यस्य निर्दिश्यमानत्वेन तस्य उदः परत्वाभावेन उदस्थात् इत्यत्र स्था इति निर्दिश्यमानस्य उदः परत्वाभावेन अत्र पूर्वसवर्णः न प्रवर्तते इति न कोऽपि दोषः। अनन्तरं सूत्रं झयोः अन्यतरस्याम् इति। झयः हः अन्यतरस्याम् इति पदच्छेदः। उदस्थास्तंभोः पूर्वस्य इति सूत्रात् पूर्वस्य इति अनुवर्तते। अनुस्वारस्य ययि परसवर्णः इत्यतः सवर्णः इति च अनुवर्तते। तत्र अनुस्वारस्य ययि परसवर्णः इति सूत्रे परसवर्णः इत्यत्र पर सवर्णः इति विभागः क्रियते। पर इति लुप्तषष्ठीकं पदम् इत्युच्यते। तत्र सवर्णशब्दे स्वरितत्वप्रतिज्ञया अत्र तत्पदम् अनुवर्तते। अतः सवर्णः इति च अत्र अनुवर्तते इत्युक्तम्। सूत्रे झयः हः इति निर्दिष्टं। झयः इति पञ्चम्यन्तम् एवं षष्ठ्यन्तं च भवितुमर्हति। हः इति पञ्चम्यन्तम् एवं षष्ठ्यन्तं च भवितुमर्हति। हकारात् परस्य झयः इत्युक्तौ अर्थः अन्यः भवति। एवं झयः परस्य हकारस्य इत्युक्तौ अर्थः अन्यः भवति। अत्र कथं व्याख्या कर्तव्या इति चेत् होडः इत्यनेन हस्य ढः स्यात् झलि पदान्ते च इत्यनेन झल्परकत्वे सति हकारस्य ढकारो विहितः। अतः हकारात् परस्य झयः असम्भवात् झयः इति पञ्चम्यन्तमेव अत्र स्वीकार्यम्। अतः झयः इति पञ्चम्यन्तम् इत्युच्यते। तस्मादित्युत्तरस्य इति परिभाषया परस्य इति लभ्यते। अतः झयः उत्तरस्य अथवा झयः परस्य इत्यर्थः भवति। अतएव शिष्ठोटि इति उत्तरसूत्रे पदान्ताज्झयः परस्य
शस्य छो वा स्यादटि इत्यर्थव्याख्याने तत्र पदान्तात् झयः परस्य इति सामानाधिकरण्येन अन्वयः संगच्छते। अतः झयः इति पंचम्यन्तं हः इति षष्ठ्यन्तम् इत्येव स्वीकरणीयम्। तथा च झयः परस्य हकारस्य पूर्वसवर्णः वा स्यात् इति सूत्रार्थः फलति। उदाहरणं वाग्हरिः। वाग्हरिः तत्र वाच् चकारः चोः कुः इति कुत्वं तस्य जलाञ्जुषोन्ते इति जस्त्वं वाग्हरिः इत्यवस्थायाम् अनेन सूत्रेण गकारात् झयः परस्य पूर्वसवर्णः विकल्पेन भवति। स च पूर्वसवर्णः कः भवति? तत्र वाग् इत्यत्र गकारः वर्तते, तत्र सवर्णाः क ख ग घ इत्येते चत्वाराः भवन्ति। ङकारस्तु न भवति अनुनासिकत्वात्। एतेषु क ख ग घेषु अन्यतमः कः अत्र हकारस्थाने भवितुमर्हति इति चेत् एवं मूले एवमुक्तं स च घोषवतो नादवतो संवृतकण्ठस्य हकारस्य तादृशः वर्गचतुर्थ एव आदेशः स्यात् इत्युक्तं। तत्र घोषवतो नादवतो संवृतकण्ठस्य हकारस्य सदृशः क ख ग घेषु अन्यतमः घकारः एव भवति। अतः घकारे आदेशे कृते वाग्हरिः इति रूपं भवति। अस्य वैकल्पिकत्वात् अभावपक्षे वाग्हरिः इति रूपं भवति। अत्र बाह्यप्रयत्नसमनीयतत्वेपि विनिगमनाविरहात् स्वरूपप्रतिपादनाय च मूले तृतीयग्रहणम्। तत्र घोषवतो नादवतो संवृतकण्ठस्य हकारस्य एतादृश प्रयत्नत्रयं घकार हकारयोः समानमेव। अतः बाह्यप्रयत्नसमनीयतत्वं वर्तते। तथा समनीयतत्वेपि विनिगमनाविरहात् स्वरूपप्रतिपादनाय च मूले प्रयत्नत्रयमपि उक्तम्। अनन्तरं परसवर्णविधिः। इतः पूर्वं पूर्वसवर्णविधिः उक्ता। इदानीं परसवर्णविधिः उच्यते। अनुस्वारस्य ययि परसवर्णः। अनुस्वारस्य ययि परसवर्णः इति पदच्छेदः। परसवर्णः इति समस्तं पदं न भवति। पर इति लुप्तषष्ठीकं पदं, सवर्णः इति अन्यत् पदम्। अतएव उदस्तास्तंभोः पूर्वस्य इत्यादौ सवर्णग्रहण अनुवृत्तिः इरोनुनासिके अनुनासिको वा इत्यत्र तदपकर्षश्च सिद्धः। तत्र सवर्णग्रहणे स्वरितत्व प्रतिज्ञया पूर्वत्र अनुवृत्तिः परत्र अपकर्षश्च सिद्धः अभवति। अन्यथा एकदेशे स्वरितत्व प्रतिज्ञा स्वीकर्तव्या भवेत्। अन्यथा एकदेशे स्वरितत्व प्रतिज्ञया सवर्णग्रहणस्य अनुवृत्तिः अपकर्षो वा कर्तव्यः स्यात्। तच्च गौरवं भवति। अतः अत्र परा इति लुप्तषष्ठीकम् इत्युक्तम्। एवञ्च अनुस्वारस्य ययि परे
परसवर्णः स्यात् इति सूत्रार्थः भवति। अत्र उदाहरणम् अंकितः। अत्र अकि धातोः इदित्वात् नुमागमे ततः क्तप्रत्यये इडागमे अंकितः इत्यत्र नुमागम नकारस्य नश्यापदान्तस्य झलि इत्यनेन अनुस्वारे तादृश अनुस्वारस्य अनेन सूत्रेण परसवर्णे नकारे कृते अंकितः इति रूपं भवति। एवमेव अंचुगतिपूजनयोः इति धातोः क्तप्रत्यये इडागमे अंचितः इति रूपं तत्रापि नकारस्य नश्चापदान्तस्य झलि इत्यनेन अनुस्वारे अनुस्वारस्य ययि परसवर्णः इति अनेन सूत्रेण परसवर्णे यकारे कृते अंचितः इति रूपं भवति। एवं कुण्ठितः, गुम्भितः, शान्तः इत्यादीनि उदाहरणानि स्मर्तव्यानि। पर इति लुप्तषष्ठीकं पदं कुतः इति प्रश्नः। परसवर्णः इति समस्तपदत्वे सवर्णग्रहणस्य अनुवृत्तौ अपकर्षे वा क्लेशः स्यात्। कीदृशः सः क्लेशः इति चेत् एकदेशे स्वरितत्वप्रतिज्ञानम् आवश्यकं स्यात्। यदि परसवर्णः इति पदं समस्तं पदं चेत् समास एकदेशस्य सवर्णपदस्य स्वरितत्वप्रतिज्ञया अनुवृत्तिर्वा अपकर्षो वा वक्तव्यः स्यात्। तच्च गौरवं भवति। अतः पर सवर्णः इति भिन्ने पदे तत्र पर इति लुप्तषष्ठीकं पदम् इति व्याख्यातम्। सूत्रे निमित्ततया ययि इति पदमुक्तं। तच्च किमर्थम् इति चेत् तच्च स्पष्टार्थम् इति प्रतिपादयति। तत्र व्यावृत्यभावात् ययि इति स्पष्टार्थम्। नाम ययि इत्यनेन निर्दिष्टेन न किंचित् व्यावर्च्यते। तत्पदाभावेपि कुत्रापि अतिव्याप्तिः न भवति। ननु दंशनम् इत्यादौ अनुस्वारस्य परसवर्णापत्तिः भवति इति चेत् तदपि न। कुत इति चेत् अनुस्वारान्तरतमस्य शकारसवर्णस्य अप्रसिद्धेः। तत्र अनुस्वारस्य अन्तरतमः यः शकारसवर्णः वर्तते सः कोऽपि नास्ति। अतः अनुस्वार अन्तरतमस्य शकारसवर्णस्य कस्यचित् वर्णस्य अप्रसिद्धेः कुत्रापि अतिप्रसंग अभावात् ययि इति स्पष्टार्थमेव इत्युक्तम्। अत्र अयम् आक्षेपः क्रियते। सूत्रकारमते नाझ्झलाविति सूत्रस्य सत्वात् अझ्झलोः सावर्ण्य अभावेपि तत्र वर्णसमाम्नाये अकार इकार उकारादीनां ह्रस्वानामेव पाठात् दीर्घाणां हलां च सवर्णसंज्ञायाः सत्वात् अनुस्वारान्तरतमः शकारसवर्णः अनुनासिकः ईकारः प्रसिद्धः अस्त्येव। अतः तत्र दंशनम् इत्यत्र अनुस्वारस्थाने परसवर्णत्वेन
शकारस्य यः अनुनासिक ईकारः सवर्णः भवति सः आदेष्टुम् अर्हति इति चेत् उच्यते। भाष्यमते अज्झलोः प्रयत्नभेदात् ईकारशकारयोः सावर्ण्याभावात् न दोषः। तत्र ईषत् स्पृष्टं स्पृष्टं विवृतं संवृतम् इति पंच आभ्यंतर प्रयत्नानि उक्तानि। भाष्यमते अज्झलोः प्रयत्नभेदात् ईकारशकारयोः सावर्ण्याभावात् न दोषः। तत्र स्पृष्टं प्रेतरं स्पर्शानाम् ईषत्पृष्ठमन्तस्थानां विवृतमूष्मणां स्वराणां च ह्रस्वस्यावर्णस्य प्रयोगे संवृतं प्रक्रियादशायां तु विवृतमेव इति मूले उक्तम्। तद्रीत्या चत्वार्येव आभ्यन्तरप्रयत्नानि दृश्यन्ते। तत्र ऊष्मणां स्वराणां च विवृतमेव प्रयत्नम् उक्तम्। तत्पक्षे ईकारशकारयोः प्रयत्नसाम्यात् सावर्ण्यं भवति। किन्तु भाष्यमते ऊष्मणाम् ईषद्विवृतं स्वराणां विवृतम् इति तयोः प्रयत्नभेदात् सावर्ण्यं न भवति। यथोत्तरं मुनीनां प्रामाण्यम् इत्यनुसारेण भाष्यमतमेव स्वीकर्तव्यम्। अतः भाष्यमतानुसारेण पंचधा आभ्यन्तरप्रयत्नः स्वीकर्तव्यः। तथा स्वीकारे ऊष्मणशकारस्य ईषद्विवृतत्वात् अचः ईकारस्य विवृतत्वात् उभयोः प्रयत्नभेदात् सावर्ण्यमेव न भवति। स्थानेन्द्रतमः इत्यत्र प्रथमान्तपाठस्य सिद्धान्तितत्वेन अनुस्वारान्तरतमः परसवर्णः अनुनासिकः आदेशः स्यात् इति अनुस्वारस्य ययीति सूत्रस्य अर्थः फलति। तत्र अनुस्वारस्य ययि परसवर्णः इत्यत्र अनुस्वारस्य स्थाने परसवर्णः भवति इत्युक्तौ अनुस्वारान्तरतमः परसवर्णः अनुनासिकः आदेशः स्यात् इति सूत्रार्थः फलति। तथा च अनुस्वारस्य अन्तरतमः परसवर्णः अत्र न लभ्यते। दंशनमित्यत्र दकारोत्तरवर्ती अनुस्वारस्य अन्तरतमः परसवर्णः न लभ्यते। यद्यपि स्थानसाम्यात् ईकारशकारयोः स्थानसाम्यं वर्तते तथापि प्रयत्नसाम्यं नास्ति। अतः अनुस्वारस्य अन्तरतमः परसवर्णः नास्त्येव। अतः दंशनम् इत्यत्र अतिप्रसंगः नास्ति। तथा च हल्येव अनुस्वारविधानेन अचिस न संभवति। अनुस्वारः हल्येव विहितः, अतः अचिपरे सः न संभवति। एवञ्च ययीति स्पष्टार्थमेव। अद्योक्तः पाठः संग्रहेण विव्रियते। तत्र उदस्तात् स्तम्भोः पूर्वस्य इत्यनेन सकारस्य पूर्वसवर्णः विहितः। एवं झयोः इति सूत्रेण झयः परस्य हस्य पूर्वसवर्णः विहितः। तत्र उभयत्रापि सवर्णग्रहणं
स्वीक्रियते। तच्च अनुस्वारस्य ई परसवर्णः इति सूत्रात् स्वीक्रियते। तत्र परसवर्णः इति समस्तं पदं न भवति। परा इति लुप्तषष्ठीकं, सवर्णः इति भिन्नं पदं। तत्र सवर्णपदे स्वरितत्वप्रतिज्ञया तदनुवृत्तिः सिद्धा भवति। एवञ्च एतत् सूत्रद्वयेन पूर्वसवर्णः विहितः। अनन्तरम् अनुस्वारस्य ययि परसवर्णः इत्यनेन परसवर्णः विहितः। अस्मिन् सूत्रे ययि इति स्पष्टार्थमेव इति व्याख्यातम्। एवं रीत्या अस्मिन् पाठे पूर्वसवर्णविधानं परसवर्णविधानञ्च अस्माभिः अवगतम् इति शुभम्।